गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। एतावत्पर्यन्तं द्रव्याणां निरूपणं समाप्तम्। इतः परं गुणानां निरूपणम् आरभ्यते। उच्यते निरूपितानि नवद्रव्याणि द्रव्यानन्तरं गुणः उद्दिष्टः अथ गुणाः परीक्ष्यन्ते। अतः द्रव्याणाम् उत्तरं द्रव्य गुण कर्म सामान्य विशेष समवाया भावाः सप्तपदार्थाः इति पदार्थानां परिगणने द्रव्याणाम् अनन्तरं गुणः अस्ति इत्यतः द्रव्यनिरूपणोत्तरं गुणानां निरूपणं क्रियते। तत्र मूलं कथमस्ति? रूपरसगन्धस्पर्शसङ्ख्या परिमाणपृथक्त्वसंयोगविभाग परत्वापरत्वगुरुत्वद्रवत्वस्नेहशब्दबुद्धि सुखदुःखेच्छाद्वेषप्रयत्नधर्माधर्मसंस्काराश्चतुर्विंशतिर्गुणाः इति। तथा च चतुर्विंशतिगुणाः विद्यन्ते। तर्हि गुणानां किं तत्र सामान्यम् इदं भवितुमर्हति इत्युक्तौ द्रव्याश्रितः गुणः। द्रव्याश्रितः गुणः नाम द्रव्येषु विद्यते इति यः सः गुणः। अतः द्रव्याश्रितत्वम् इदं गुणसामान्यस्य लक्षणं भवितुमर्हति। यद्यपि क्रियापि द्रव्याश्रिता तथापि सकलद्रव्येषु गुणः अस्ति, क्रिया तु आकाशादिचतुष्टये नास्ति इति विशेषः। तर्हि गुणः द्रव्याश्रितत्वम् इदं गुणस्यैव कथं भवितुमर्हति? क्रिया अपि द्रव्यमेव आश्रित्य तिष्ठति खलु। अतः गुणः क्रिया इदं द्वयं द्रव्यमाश्रित्यैव तिष्ठति। द्रव्यं विना तेषां सत्ता नाम अस्तित्वमेव न सम्भवति। अतः द्रव्याश्रितत्वम् इति इदं क्रियायामपि सम्भवति खलु। गुणः एव द्रव्याश्रितः इति कथं वक्तुं शक्यते इति चेत्, यद्यपि क्रिया अपि द्रव्यमाश्रित्यैव तिष्ठति तथापि क्रिया या अस्ति सा सकलद्रव्येषु न विद्यते। गुणस्तु सकलद्रव्येषु विद्यते। नाम यः कश्चित् गुणः द्रव्ये विद्यते एव, किन्तु क्रिया तथा नास्ति। क्रिया मूर्तगुणेष्वेव सम्भवति। अत एव क्रियावत्वं मूर्तत्वम् इति पूर्वमागतम्। तथा च पृथिव्यप्तेजो वायु मनस्सु एव क्रिया सम्भवति। आकाशादिचतुष्टये तु नाम विभुद्रव्येषु क्रिया न सम्भवति। अतः क्रिया तु आकाशादिचतुष्टये नास्ति इत्यतः विशेषः अस्ति। अतः इदं सम्यक् वक्तुं शक्यते यत् द्रव्याश्रितत्वं गुणस्य इति सामान्यतया वक्तुं शक्यते, किन्तु क्रियायाः तथा नास्ति। सकलद्रव्याश्रितत्वम् इति इदं न सम्भवति इति विशेषः। तत्रापि गुणानां पुनः कश्चन विभागः विद्यते, विशेषगुणाः इति। नाम विशेषगुणाः इति गुणेषु केचन विद्यन्ते। ते के इति चेत् अत्र ज्ञायते। 24 गुणेषु केचन गुणाः विशेषगुणाः भवन्ति। ते च रूपं गन्धो रसस्पर्शः स्नेहः सांसिद्धिको द्रवः बुद्ध्यादिभावनान्ताश्च शब्दो वैशेषिका गुणाः इति अत्र विशेषगुणानां परिगणना कृता। रूपं रसः गन्धः स्पर्शः, रूप रस गन्ध स्पर्श स्नेहः सांसिद्धिको द्रवः नाम सांसिद्धिकद्रवत्वम् इत्यर्थः। बुद्ध्यादि भावनान्ताः इत्यनेन बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्काराः इति एते गुणाः अभिप्रेताः। शब्दः अपि एकः विशेषः गुणः। अत्र श्लोके बुद्ध्यादि भावनान्ताः इत्यस्य गुणगणने बुद्धिगुणम् आरभ्य संस्कारपर्यन्ताः ये नवगुणाः विद्यन्ते ते विशेषगुणाः इत्यर्थः। ततः च आहत्य परिगणना क्रियते चेत् 16 गुणाः अत्र विशेषगुणत्वेन परिगणिताः इति ज्ञायते। अत्र 16 गुणाः विशेषगुणत्वेन परिगणिताः। एतान् विहाय अन्ये गुणाः द्रव्यसामान्यगुणाः इति नैव परिचिन्तनीयम्। नाम तर्हि एते विशेषगुणाः खलु 16। एतदतिरिच्य ये गुणाः विद्यन्ते ते गुणाः किं सामान्यगुणाः इति अस्माभिर्वक्तुं शक्यते वा इति चेत् सामान्यगुणाः इति वक्तुं न शक्यते। किमर्थं? सामान्यगुणः इत्यस्य कः आशयः? विशेषगुणाः नाम क्वचिदेव द्रव्येषु विद्यन्ते, सामान्यगुणाः नाम सर्वेषु द्रव्येषु विद्यन्ते इति भाति। अतः सामान्यगुणाः अन्ये एतदतिरिक्ताः गुणाः सामान्यगुणाः इति
न चिन्तनीयं। किमर्थं? यतः एतेषां परित्यागे के गुणाः अवशिष्टाः? संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व नैमित्तिकद्रवत्वम् इत्येते गुणाः। अत्र नैमित्तिकद्रवत्वं यदस्ति, नैमित्तिकद्रवत्वं तु पृथिव्याम् एवं तेजसि उभयत्रापि विद्यते। अतः उभयत्रैव विद्यते, अन्यत्र न विद्यते इत्यतः एवमेव गुरुत्वमपि पृथिवी जलयोरेव विद्यते, न तु अन्यत्र। इत्यतः किं भवति? सामान्यगुणाः इति एतेषाम् इति एवं रीत्या परिगणनं कर्तुं नैव शक्यते। एतेषु संख्यादिपञ्चकं नाम संख्या परिमाण पृथक्त्व संयोग विभागः, संख्या परिमाण पृथक्त्व संयोग विभागाः इति ये गुणाः ते द्रव्यसामान्ये वर्तन्ते। नाम द्रव्यसामान्ये विद्यन्ते नाम नवद्रव्येष्वपि एते पञ्चगुणाः विद्यन्ते एव। अन्ये गुणाः तु द्रव्यसामान्ये न सन्ति, अपि तु तेऽपि द्रव्यविशेषे एव सम्भवति। यतः परत्वापरत्वं नाम दैशिकं कालिकम् इति उच्यते। तर्हि तदा किं जातं? सर्वत्र द्रव्येषु नास्ति इत्येव अनेन परिज्ञायते। अतः तेऽपि द्रव्यविशेषे विद्यन्ते, तथापि न ते विशेषगुणाः। द्रव्यविशेषे विद्यन्ते इत्यतः विशेषगुणाः नाम इति चेत् ते विशेषगुणाः अपि न भवन्ति। अतः विशेषगुणः इत्यस्य सामान्यगुणभिन्नगुणः इति नार्थः, किन्तु व्यावर्तकाः इत्यर्थः। व्यावर्तकाः नाम भेदजनकाः, अन्येभ्यः द्रव्येभ्यः भेदं सम्पादयितुं ते योग्याः भवन्ति। इदानीं पश्यन्तु, बुद्ध्यादिभावनान्ताः ये नवगुणाः सन्ति ते आत्मन्येव विद्यन्ते इत्यनेन आत्मनः भेदं सम्पादयन्ति। एते गुणाः अन्येभ्यः आत्मापेक्षया अन्येभ्यः द्रव्येभ्यः आत्मनः भेदं सम्पादयन्ति एते नवगुणाः। इत्येवमेव रीत्या गन्धं स्वीकुर्मश्चेत् गन्धवती पृथिवी इत्यनेन किं जातं? गन्धवत्वं पृथिव्यामेव अस्ति इत्यनेन अन्येभ्यः पृथिव्याः भेदः सिद्ध्यति। इत्येवं रूपेण विशेषगुणाः भेदं सम्पादयन्ति इति वक्तव्यं, न तु सामान्यगुणभिन्नाः विशेषगुणाः इति अत्र चिन्तनीयम्। अत्र एकं निमिषम्। इदानीं वैशेषिकसूत्राणि इति सन्ति। अस्माकं न्यायदर्शनस्य न्यायसूत्राणि, वैशेषिकदर्शनस्य च वैशेषिकसूत्राणि इति भवन्ति। तत्र कणादमहर्षिणा सूत्राणि रचितानि। तत्र गुणानां सूत्रमस्ति, नाम गुणबोधकं सूत्रं किञ्चिदस्ति। तत् सूत्रं कथमस्ति इत्युक्तौ रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोगविभागौ परत्वापरत्वे बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति अस्ति। किं? रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोगविभागौ परत्वापरत्वे बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति तत्र सूत्रमस्ति। तथा च तत्र किं जातं? गुरुत्व द्रवत्व स्नेह संस्कार धर्माधर्म शब्दाः तत्र न परिगणिताः। नाम तत्र सूत्रे तेषां श्रवणं नास्ति, तद्बोधकशब्दस्य प्रयोगः न कृतः। तथापि भगवता भाष्यकारेण प्रशस्तपादेन, नाम तस्य प्रशस्तपादाचार्यैः प्रशस्तपादभाष्यम् इति रचितं वैशेषिकसूत्राणां। तत्र सूत्रे अन्ते च शब्दः अस्ति। बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति च शब्दः, नाम चकारः अस्ति तत्र। तेन अन्येपि अनुक्ताः, नाम सूत्रे अनुक्ताः अन्येपि नाम एते गुणाः गुरुत्वद्रवत्वस्नेह संस्कारधर्माधर्म शब्दाख्याः गुणाः अपि परिगणनीयाः इति सूत्रोक्तचशब्देन तेऽपि समुचिताः। नवीननैयायिकास्तु एतेषां कांश्चन गुणान् परित्यजन्ति। एतेषु केचन ते सन्ति इति अन्येषाम् अपेक्षा नास्ति। यथा स्नेहः इति यः गुणः अस्ति तस्य अपेक्षा नास्ति इति एवं रीत्या नव्यनैयायिकाः इति ये भवन्ति ते एतेषु गुणेषु केषाञ्चित् परित्यागं कुर्वन्ति इति। इतः परम् एकैकस्य एतावता गुणानां सामान्यतया परिचयः जातः। इतः परं
विशिष्य गुणानां निरूपणं क्रियते। अत्र रूपस्य लक्षणं ग्रन्थः कथमस्ति? चक्षुर्मात्रग्राह्यो गुणो रूपं तच्च शुक्लनीलपीतरक्तहरितकपिशचित्रभेदात् सप्तविधं पृथिवी जलतेजो वृत्ति तत्र पृथिव्यां सप्तविधम् अभास्वरशुक्लञ्जले भास्वरशुक्लं तेजसी इति अस्ति। अत्र मूले चक्षुर्मात्रग्राह्यः इत्यत्र ग्राह्यः इति शब्दः अस्ति। ग्राह्यशब्दस्य कः अर्थः? ग्रहविषयः। ग्रहः नाम किं? ग्रहः नाम ज्ञानम्। एवमेव तर्हि ज्ञानविषयः, ग्राह्यः नाम ज्ञानविषयः इत्यर्थो लभ्यते। अनन्तरं चक्षुर्मात्र इति मात्रशब्दः अस्ति। मात्रशब्दस्य इतरेन्द्रियग्राह्यत्वस्य निराकरणं क्रियते। इतरेन्द्रियग्राह्यत्वं निराकरोति मात्रशब्दः, नाम इतरव्यावर्तकः भवति मात्रशब्दः। एवञ्च चक्षुर्मात्र ग्राह्यः नाम चक्षुरिन्द्रियेण यज्ञानं जायते तादृशज्ञाने विषयः इति अर्थः चक्षुर्ग्राह्यः इत्यस्य अर्थः। मात्रशब्दनिवेशात् चक्षुर्भिन्नेन्द्रियेण अग्राह्यः नाम चक्षुरिन्द्रियेण गृह्यते, चक्षुर्भिन्नेन्द्रियेण च न गृह्यते यत् स तद्भवति रूपम् इति अर्थः लभ्यते। तदेव उच्यते। एवञ्च चक्षुर्जन्यज्ञानविषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्यज्ञानविषयत्व अभाववत्वे सति गुणत्वं रूपस्य लक्षणम् इति रूपस्य लक्षणं पर्यवस्यति। तथा च चक्षुरिन्द्रियजन्यं ज्ञानं कीदृशं भवति? रक्तो घटः, नीलो घटः इत्यादि ज्ञानं भवति। तादृशज्ञानविषयत्वं रक्तरूपे नीलरूपे अस्ति। एवं रक्तो घटः इति ज्ञानं किं चक्षुर्भिन्नेन्द्रियेण भवितुमर्हति वा? रक्तः इति अंशः तु नैव ज्ञायते। चक्षुः निमील्य चक्षु अथवा अक्ष्णोः निमीलनं कृत्वा अस्माभिः रक्तः अथवा नीलः पीतः इत्यादि वर्णस्य ग्रहः अस्माकं न भवति इत्यतः चक्षुर्भिन्नेन्द्रियजन्यं यज्ञानं भवति अन्यदेव किञ्चित् ज्ञानं तादृशज्ञाने च रक्तरूपं न विषयः। अतः चक्षुर्भिन्नेन्द्रियजन्यज्ञान विषयत्व अभाववत्वम् अपि रूपे तत्र रक्तरूपे अस्ति। एवं रक्तरूपञ्च गुणः भवति इत्यतः तत्र गुणत्वमपि अस्ति इति समन्वयो भवति। इदं लक्षणं रूपे समन्वीयते। श्रूयते खलु? आम्, इदानीं श्रूयते। रूपस्य ज्ञानं चक्षुषा भवति। कथं? शुक्लः पटः, रक्तं पुष्पं, हरितं पत्रम् इत्यादि। अतः रूपं चक्षुर्जन्यज्ञानस्य विषयः भवति। चक्षुरितरेण घ्राणरसनादिना नाम रसनादि इन्द्रियेण रूपस्य ज्ञानं न भवति। जिह्वया वा घ्राणेन वा किं वर्णस्य ग्रहणं संभवति? न संभवति। अतः रूपं चक्षुर्भिन्नैः इन्द्रियैः अग्राह्यं न गृह्यते, तदिन्द्रियजन्यज्ञानविषयः न भवति इत्यर्थः। अतः द्वितीयं दलमपि समन्वितं भवति। एवं रूपं गुणः इति तत्र गुणत्वमपि अस्ति इति समन्वयः। अतः समन्वयः सुलभः। इदानीं तर्हि त्रेधा नाम दलत्रयम् आगतम् अत्र। यथा वायुलक्षणेपि दलद्वयम् आगतम्, अत्र दलत्रयं। किं तत्? चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वम् इति, चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्व अभाववत्वमिति, गुणत्वमिति इति दलत्रयम् आगतम्। इदानीम् एकैकस्यापि दलस्य अतिव्याप्ति अव्याप्ति असम्भव इत्यादि इति दोषत्रयवारकत्वं वक्तव्यं। दोषत्रयेषु अन्यतमदोषस्य वारकत्वं वक्तव्यं। तदेव अत्र उच्यते। गुणत्वमात्रोक्तौ नाम रूपस्य लक्षणं गुणत्वम् इति उच्यते। नाम गुणत्वं यत्र विद्यते तद्रूपम् इति यदा लक्षणम् उच्यते तर्हि कः क्लेशः? रसादयः अपि गुणाः एव, तर्हि तत्रापि गुणत्वं विद्यते इत्यतः गुणत्वमात्रोक्तौ रसादिगुणेषु अतिव्याप्तिः। अतः रूपलक्षणं यदि गुणत्वमात्रं स्यात् तर्हि अतिव्याप्तिरूपदोषः स्यात्। तद्वारणाय चक्षुर्ग्राह्यत्वम् उक्तं, नाम चक्षुरिन्द्रियजन्यज्ञानविषयत्वम् अथवा प्रत्यक्षविषयत्वम् इति अत्र तद्दलं निवेशितं। रसः चक्षुषा न गृह्यते, चक्षुषा रसस्य ग्रहणं न भवति, अतः तत्र अतिव्याप्तिदोषः वार्यते। तदुभयम् आत्रोक्तौ नाम चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति गुणत्वम् इति एतदेव रूपस्य लक्षणं यदि स्यात् तदा संख्यायामतिव्याप्तिः। यतः एकत्वादिसंख्या चक्षुषा गृह्यते, गुणश्च चक्षुषा ग्रहीतुं शक्यते वा न वा? एकः घटः, द्वौ घटौ, त्रयः घटाः इति
चक्षुषा गृह्यते संख्या, तर्हि रूपापेक्षया संख्या भिन्नः एव अस्ति गुणः इत्यतः तत्र रूपलक्षणस्य संख्यायाम् अतिव्याप्तिः इति अतिव्याप्तिर्दोषः भवति। तद्वारणार्थम् अतः चक्षुर्भिन्नेन्द्रिय अग्राह्यत्वम् चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्व अभाववत्वम् इति दलं निवेश्यते। संख्या तु त्वचापि गृह्यते, नाम चक्षुरिन्द्रियेणापि ज्ञायते, एवं स्पृष्ट्वापि, नाम अन्धः अपि जानाति वा न वा संख्यां, स्पृष्ट्वा अस्माभिः ज्ञातुं शक्यते कति घटाः सन्ति इति। अतः संख्या चक्षुर्भिन्न त्वगिन्द्रियेणापि गृह्यते, नाम भिन्न त्वगिन्द्रियजन्य प्रत्यक्ष विषयत्वमपि तत्र अस्ति। अतः प्रकृते तु लक्षणे किमस्ति, चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्व अभाववत्वम् इत्यस्ति। अतः तद्दलं संख्यायां नास्ति इत्यतः संख्यायाम् अतिव्याप्तिर्वार्यते। संख्या तु त्वचापि गृह्यते इति नातिव्याप्तिः। इत्थं दलत्रयमपि सार्थकम्। अतः दलत्रयघटितं लक्षणमिदं वक्तव्यमेव इति। इदानीं सप्तविधानि रूपाणि सन्ति। किं? शुक्ल नील पीत रक्त हरित कपिश चित्रभेदात् सप्तविधम् इति सप्तविधानि रूपाणि। तानि सर्वाणि पार्थिवपदार्थेषु सन्ति। नीलः अंगारः, रक्तं जपाकुसुमं, हरितं तृणं, कपिशो गौः, पीतं आम्रफलं, शुक्लः पटः इति। चित्रवर्णः मयूरः। मयूरः नाम किं? पिकाक्। तत् चित्रवर्णः। चित्रवर्णः नाम किं? सर्वेषां नाम बहूनां वर्णानाम् एकत्र यदा समावेशः भवति तत्र चित्रवर्णः इति उच्यते। तद् अतिरिक्तमेव रूपम् इति अङ्गीक्रियते। तत्रैव कश्चन विचारः भवति। नानावर्णैः तन्तुभिः आरब्धे पटे कीदृशं रूपं भवति? इदानीं प्रायः अस्माभिः यद्ध्रियते सिंगल कलर मल्टी कलर इत्युच्यते खलु। इदं यद् मल्टी कलर अस्ति तदेव चित्रवर्णः, चित्ररूपं नाम। नानावर्णैः तन्तुभिः आरब्धे पटे कीदृशं रूपम्? एकैकभागे एकैकं रूपम् इति तु न सम्भवति। नाम एवं रूपेण वर्णः एकस्मिन् पटे कः वर्णः स्यात् भवति चेत् सिंगल कलर चेत् रक्तवर्णः वा स्यात्, श्वेतवर्णः वा स्यात्, नीलवर्णः वा स्यात्। मल्टी कलर इति यदा उच्यते तदा किं वक्तुं शक्यते? किं पटे अस्मिन् भागे अयं वर्णः, अस्मिन् भागे अयं वर्णः इति वक्तुं शक्यते वा इति आशंका। शक्यते खलु इति भाति, किन्तु एवं रूपेण वक्तुं नैव शक्यते। तत्र आहत्य तत्र चित्ररूपम् इति अतिरिक्तमेव रूपमस्ति इति अङ्गीकर्तव्यम्। किमर्थम् इति चेत् रूपं यदस्ति तत् व्याप्यवृत्ति गुणः इति उच्यते। व्याप्यवृत्ति नाम कः आशयः? सर्वत्र व्याप्य तिष्ठति, आश्रयं सर्वत्रापि व्याप्य तिष्ठति, एकमेव। तत्र नाना इति न भवति। तत्र नाम एकं रूपं सर्वत्र आश्रयं द्रव्यं व्याप्य तिष्ठति। तर्हि एकः एव पटः आश्रयः वर्णस्य रूपस्य, तर्हि तत्र एकमेव रूपं भवितुमर्हति। नानारूपाणाम् एकत्र समावेशः इति न सम्भवति। अतः नानारूपाणि यत्र एकत्र भवन्ति तत्र चित्ररूपम् इति अतिरिक्तं रूपमित्येव अङ्गीक्रियते। तदेव उच्यते एकैकभागे एकैकं रूपम् इति तु न सम्भवति। किमर्थं? न्यायमते रूपं प्रदेशवृत्ति न भवति। प्रदेशवृत्ति नाम किम्? एकस्मिन् प्रदेशे अस्ति अपरस्मिन् प्रदेशे नास्ति इत्येवं रूपेण न भवति। तत् व्याप्यवृत्ति। तस्य अर्थः कः? नाम समग्रे अवयविनि एकमेव रूपं भवति। अवयवी नाम किम्? एंड प्रोडक्ट इति वक्तुं शक्यते। नाम पटः, घटः, यदुत्तरं पुनः किमपि तस्य निर्माणं न सम्भवति तद्भवति अन्त्यावयवी इति उच्यते। अवयविनि तत्र एकमेव रूपं भवेत्। अतः तादृशे पटे नाम नानावर्णविशिष्टे पटे चित्रनामकं विलक्षणम् एकमेव रूपम् अङ्गीक्रियते। तदा एकमेव रूपं चित्ररूपम् इत्यङ्गीक्रियते। तदा आशंका भवेत्। इदानीं पानकम् इति किञ्चित् तत् साफ्ट् ड्रिङ्क्, कूल् ड्रिङ्क् वदस्ति किमपि, तत्र किम्? आम्लरसः एवं शर्करा द्वयमपि मिलित्वा, अथवा इदानीं लैम् ज्यूस् उच्यते खलु, लैम् ज्यूस् इति उच्यते। अत्र किं क्रियते? शर्करापि संयोज्यते, जम्बीररसस्य तत्र रसः अपि भवति। द्वयोः अपि तत्र भेदः अस्ति वा न वा? द्वयोः भेदः अस्ति रसे, नाम तत्र टेस्ट् मध्ये भेदः अस्ति। तदेव तदानीं किं, कः तत्र विलक्षणः रसः अस्ति वा अथवा तत्र किमपि एकः एव रसः अस्ति वा इति भवति शङ्का। तर्हि तत्रापि चित्ररसः इति किमपि अङ्गीकर्तव्यं खलु। केवलं मधुरमेव नास्ति, केवलं
किम् आम्लरसः एव अस्ति इत्यपि वक्तुं नैव शक्यते। तर्हि तत्र किं चित्ररसः इत्यस्ति इत्यङ्गीक्रियते वा इति भवति शङ्का। ननु जले जम्बीररसस्य शर्करायाश्च मेलने पानकं भवति, किं तत्र चित्ररसः इति पृथग् रसः कल्प्यते? एवमेव गन्धः द्विविधः, सुरभिगन्धः असुरभिगन्धः, नाम सुगन्धः दुर्गन्धः इति। तदा कपालद्वयमस्ति, एकस्मिन् सुगन्धः अस्ति, अपरस्मिन् दुर्गन्धः अस्ति। एतत् कपालद्वयेन यत्र घटः यदा निर्मीयते तदा किं तत्र नूतनः चित्रगन्धः इति किमपि भवति वा? एवं सुरभिगन्धवता असुरभिगन्धवता च द्वाभ्यां कपालाभ्यां घटः जायते, किं तत्रापि चित्रगन्धः अस्ति? तत्रापि चित्रगन्धः अस्ति इत्यङ्गीक्रियते वा? नास्ति। तादृशे पानके रस एव नास्ति, रसः आस्वाद्यते जम्बीरस्य शर्करायाश्च पृथगेव, न तु ताभ्यां पानके कश्चन नूतनः रसः उत्पद्यते। नापि असुरभ्य अवयवारब्धे कपालारब्धे घटे कोऽपि गन्धः, कपालद्वयगत एव तत्र गन्धः अनुभूयते। तथा च गन्धविषये रसविषये च एवं रूपेण अङ्गीकारः नास्ति, रूपविषये तु अङ्गीकारः अस्ति। तर्हि आशंका भवति खलु, नन्वेवं तर्हि किं चित्ररूपाङ्गीकारेण? मास्तु चित्ररूपमिति। नैकवर्णैः नाम नानावर्णैः तन्तुभिः उत्पन्ने पटे रूपमेव नास्ति, तत्र गतानि एव रूपाणि तत्रापि दृश्यन्ते इति भवतु। यथा वा कपालद्वये विद्यमान गन्धद्वयमेव गधे अनुभूयते इत्युच्यते, तद्वदेव नानातन्तुषु विद्यमानानि नानारूपाण्येव पटेऽपि दृश्यन्ते। तर्हि तत्र पटे रूपमेव अतिरिक्तं रूपमेव मास्तु इति आशंका क्रियते चेत् तत्र क्लेशः अस्ति। तत्र तन्तुगताः एव वर्णाः उपलभ्यन्ते इत्युच्यतां न एवं वक्तुं शक्यते, एवं रीत्या वक्तुं नैव शक्यते। किमर्थं? यदि तत्र पटे किमपि रूपमेव न स्यात्, भवता किमुक्तं? पटे अतिरिक्तं रूपं किमपि नास्ति, तन्तुगतरूपाण्येव तत्रापि दृश्यन्ते इति यदि उच्यते, तर्हि किं जातं? पटस्य साक्षात्कारो भवति वा न वा? चक्षुषा चित्रपटस्य दर्शनं भवति वा न वा इत्युक्तौ भवति। तत् चित्रपटं सः चित्रपटः इति तत्र अस्माकं ज्ञानं भवति। तर्हि रूपं विना यदि पटे रूपमेव किमपि न स्यात्, तन्तुषु एव रूपाणि स्युः, तर्हि पटस्य प्रत्यक्षमेव न स्यात्, पटस्य चक्षुषा ग्रहणमेव न स्यात्। तदेव उच्यते। यदि तत्र पटे किमपि रूपं न स्यात् तर्हि पटस्य चाक्षुषप्रत्यक्षमेव न स्यात्, चक्षुरिन्द्रियेण तादृशपटस्य प्रत्यक्षमेव न स्यात्। किमर्थं? द्रव्यचाक्षुषप्रत्यक्षं प्रति रूपस्य कारणत्वात्। कीदृशस्य द्रव्यस्य चक्षुषा प्रत्यक्षं भवति, चक्षुषा ज्ञानं भवति इत्युक्तौ रूपं यत्र अस्ति। अत एव वायोः चक्षुषा प्रत्यक्षं नास्ति। किमर्थं? वायो रूपं नास्ति इत्यत एव। एवञ्च अतः न हि तन्तुगतेन रूपेण पटस्य प्रत्यक्षं भवति। तन्तुगतमेव रूपं खलु तत्र भाति इत्युक्तौ तन्तुगतरूपेण तन्तोः प्रत्यक्षं भवति, न तु पटस्य। पटस्य प्रत्यक्षं प्रति तु पटगतरूपमेव तत्र कारणम् अपेक्षते, न हि तन्तुगतेन रूपेण पटस्य प्रत्यक्षं सम्भवति। अन्यदीयरूपेण अन्यस्य ग्रहण अयोगात्। तदा सति कः क्लेशः भवेत्? अन्यगतगुणेन, नाम इदानीं तेजसि रूपमस्ति, तेन किं वायोः प्रत्यक्षं भवति वा? वायोः तु कदापि प्रत्यक्षं न भवति। अतः अन्यदीयेन रूपेण अन्यस्य ग्रहण अयोगात्। अतः अगत्या तत्र चित्राख्यं विलक्षणं रूपम् अङ्गीकर्तव्यम्, अङ्गीकार्यं। तथा च चित्ररूपमिति अतिरिक्तं रूपम् अङ्गीकर्तव्यमेव इति उच्यते। अत्रैव समापयामः।